एकः ग्रामः अस्ति। ग्रामे एकः धनिकः अस्ति। सः महान् धनिकः। तस्य सुन्दरं भवनम् अस्ति, पत्नी अस्ति, पुत्राः सन्ति, गृहे सेवकाः सन्ति, कृषिभूमिः अस्ति, सर्वमपि अस्ति। तस्य कापि न्यूनता नास्ति। अतः सः सर्वदा उपविशति, तथा सः धनिकः तिष्ठति। परन्तु आश्चर्यं नाम तस्य समीपे सर्वमपि अस्ति, किन्तु सः धनिकः निद्रां न प्राप्नोति। रात्रौ निद्रामेव कर्तुं सः न शक्नोति। एकदा सः स्वगृहे उपविष्टवान् आसीत्, चिन्तनं कुर्वन् आसीत्। तस्मिन्नपि दिने तस्य निद्रा न आगता। किमर्थं मम एवं भवति इति तस्य मनसि महती चिन्ता उत्पन्ना। तस्मिन्नेव समये दूरतः सः एकं गीतं शृणोति। मधुरं गीतम् आसीत्। कः एवं गायति इति सः न जानाति। तथापि पश्यामि इति चिन्तयित्वा सः गीतस्य ध्वनिम् अनुसरन् अग्रे अग्रे गच्छति। तस्य गृहतः समीपे एव एकं कुटीरं पश्यति सः। तस्मिन् कुटीरे कश्चन निर्धनः आसीत्। सः तत्र शयनं कृतवान् आसीत्। शयनं कृत्वा भित्तिम् आलम्ब्य शयनं कृत्वा उच्चैः गायन् आसीत्। सन्तोषेण सः गायति। तस्य मुखे सन्तोषः दृश्यते। तद्दृष्ट्वा धनिकस्य आश्चर्यं भवति। अतः सः प्रश्नं पृच्छति, भोः मित्र, भवान् एतावता आनन्देन गायन्नस्ति, भवतः आनन्दस्य किं कारणम् इति पृच्छति। तदा सः निर्धनः उत्तरं वदति, महाशय, मम समीपे धनं किमपि नास्ति, सत्यं, तद् अहं जानामि। किन्तु अहं बहिः पश्यामि, प्रकृतिं पश्यामि। इदानीं प्रकृतिः कथं शोभते। वसन्तकालः अस्ति, सर्वत्र पुष्पाणि विकसन्ति, भ्रमराः सञ्चारं कुर्वन्ति। वसन्तकालस्य सौन्दर्यं सर्वत्र दृश्यते। एतद् अस्ति, अहं तद् पश्यामि। भवान् वस्तुतः किं करोति? मम समीपे तत् नास्ति, एतत् नास्ति, अन्यत् नास्ति, तदेव चिन्तनं करोति। यद्यपि भवतः समीपे बहु अस्ति, तथापि भवान् यत् नास्ति तस्य विषये चिन्तनं करोति, अतः दुःखम् अनुभवति। अहं यत् अस्ति तस्य विषये चिन्तनं करोमि, अतः अहं सुखम् अनुभवामि। एतदेव रहस्यम् इति निर्धनः वदति। तस्य वचनं श्रुत्वा धनिकस्य ज्ञानोदयः भवति। सत्यमेव खलु, वयं सर्वदापि यद् अस्ति तस्य विषये चिन्तनं कुर्मः चेत् सन्तोषम् अनुभवामः। यत् नास्ति तस्य विषये एव चिन्तनं कुर्मः चेत् वयमपि दुःखम् अनुभवामः। कथायाः अर्थः ज्ञातः? धन्यवादः। नमो नमः।